प्रकटीशो वासुदेव प्रद्युम्नो अमितः विक्रमः शंकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपैकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणदोक्षजः श्रीधरं पुंडरीकाक्ष सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतनां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धैर्विमोचनः भूतवासो गिरावासः श्रीनिवासः श्रीपतिः अच्युतानन्द गोविन्दो विष्णु वेंकटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतिदं कृतनं यस्य विष्णोऽमिततेजसः त्रिकाले यः पटे नित्यं पापं तस्य न विदते राजद्वारे पठे धीरे संग्रामे रिपुसंकटे भूत सर्व पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदा दिष्टां लोके तात् प्राप्नोत् धनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुर्लोकैकसोपनां सर्वदुःखैकनाशनां सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने श्रीमाधवेङ्कटनादाय श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं ॐ वेङ्कटेशो वासुदेव प्रद्युम्नो अमितः विक्रमः शंकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो
वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपैकृष्णः केशवो गरुडध्वजः वराहो वामनः चैव नारायणादोक्षजः श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतनां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धैर्विमोचनः भूतवासो गिरावासः श्रीनिवासा श्रीपतिः अच्युतानन्द गोविन्दो विष्णु वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतिदं कृतनं यस्य विष्णोऽमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विदते राजद्वारे पठे धीरे संग्रामे रिपुसंकटे भूत सर्व पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदा दिष्टां लोके तात् प्राप्नोत्यनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुर्लोकैकसोपनां सर्वदुःखैकनाशनां सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने श्रीमाधवेङ्कटनादाय श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णम् ॐ वेङ्कटेशो वासुदेव प्रद्युम्नो अमितः विक्रमः शङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपैकृष्णः केशवो गरुडध्वजः
वराहो वामनश्चैव नारायणादोक्षजः। श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः। श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः। रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः। चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतनां भवकृद्भवनाशनः। श्रीरामो रामभद्रश्च भावबन्धैर्विमोचनः। भूतवासो गिरावासः श्रीनिवासः श्रीपतिः। अच्युतानन्द गोविन्दो विष्णुवेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। इतिदं कृतनं यस्य विष्णोऽमिततेजसः। त्रिकाले यः पठे नित्यं पापं तस्य न विदते। राजद्वारे पठे धीरे संग्रामे रिपुसंकटे। भूत सर्व पिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यदा दिष्टां लोके तात् प्राप्नोत्यनाशंस्याम्। ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम्। विष्णुर्लोकैकसोपनां सर्वदुःखैकनाशनां। सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम्। मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं। स्वामी पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने। श्रीमाधवेङ्कटनादाय श्रीनिवासाय ते नमः। श्रीनिवासाय ते नमः। श्रीनिवासाय ते नमः। इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णम्। ॐ वेङ्कटेशो वासुदेव प्रद्युम्नो अमितः विक्रमः। शङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासनः। सृष्टिकर्ता जगन्नादो माधवो भक्तवत्सलः। गोविन्दो गोपैकृष्णः केशवो गरुडध्वजः। वराहो वामनश्चैव नारायणादोक्षजः। श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः। श्रीनृसिंहो महासिंह
सूत्राकारः पुरातनः रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतनां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धै विमोचनः भूतवासो गिरावासः श्रीनिवासः श्रीपतिः अच्युतानन्द गोविन्दो विष्णु वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतिदं कृतनं यस्य विष्णोऽमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विदते राजद्वारे पठे धीरे संग्रामे रिपुसंकटे भूत सर्व पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदा दिष्टां लोके तात् प्राप्नोत्यनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुर्लोकैकसोपनां सर्वदुःखैकनाशनां सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने श्रीमाधवेङ्कटनादाय श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं ॐ वेङ्कटेशो वासुदेव प्रद्युम्नो अमितः विक्रमः शङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नादो माधवो भक्तवत्सलः गोविन्दो गोपैकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणदोक्षजः श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो
ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतनां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धै विमोचनः भूतवासो गिरावासः श्रीनिवासा श्रीपतिः अच्युतानन्द गोविन्दो विष्णु वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतिदं कृतनं यस्य विष्णोमिततेजसः त्रिकाले यः पटे नित्यं पापं तस्य न विदते राजद्वारे पठे धीरे संग्रामे रिपुसंकटे भूत सर्व पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदा दिष्टां लोके तात् प्राप्नोत्यनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुलोकैकसोपनां सर्वदुःखैकनाशनां सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने श्रीमाधवेङ्कटनादाय श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्मे वेङ्कटेशस्तोत्रं सम्पूर्णम् ॐ वेङ्कटेशो वासुदेव प्रद्युम्नो अमितः विक्रमः शङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपैकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणदोक्षजः श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतनां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धै विमोचनः
भूतवासो गिरावासः श्रीनिवासा श्रीपतिः अच्युतानंद गोविंदो विष्णु वेंकटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतिदं कृतनं यस्य विष्णोऽमिततेजसः त्रिकाले यः पटे नित्यं पापं तस्य न विदते राजद्वारे पठे धीरे संग्रामे रिपुसंकटे भूत सर्व पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदा दिष्टां लोके तात् प्राप्नोत्यनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुर्लोकैकसोपनाम् सर्वदुःखैकनाशनाम् सर्वेश्वर्यप्रदं नृणाम् सर्वमङ्गलकारकम् मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने श्रीमाधवेङ्कटनादाय श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्मे वेङ्कटेशस्तोत्रं सम्पूर्णम् ॐ वेङ्कटेशो वासुदेव प्रद्युम्नो अमितः विक्रमः शङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपैकृष्णः केशवो गरुडध्वजः वराहो वामनः चैव नारायणदोक्षजः श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतनां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धैर्विमोचनः भूतवासो गिरावासः श्रीनिवासा श्रीपतिः अच्युतानन्दगोविन्दो विष्णुवेङ्कटनायकः सर्वदेवैकशरणं
सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः इतिदं कृतनं यस्य विष्णोऽमिततेजसः त्रिकाले यः पटे नित्यं पापं तस्य न विदते राजद्वारे पठे धीरे संग्रामे रिपुसंकटे भूत सर्व पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदा दिष्टां लोके तात् प्राप्नोत्यनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुर्लोकैकसोपनां सर्वदुःखैकनाशनां सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने श्रीमाधवेङ्कटनादाय श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः श्रीनिवासाय ते नमः इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णम्।